श्रीसूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुःसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम् प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुःसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम् प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं
जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तम् समाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवेः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम् प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तम् समाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवेः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम् प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तम् समाहितः
मन्त्रेस्तु विविधैः सौरैः ऋग्यजुः संभवे। उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः। खद्योताय च शान्ताय कारणत्रय हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं। त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यं उमायः पतये नमः। नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम्। प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम्। अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम्। ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुः संभवे। उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः। खद्योताय च शान्ताय कारणत्रय हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं। त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यं उमायः पतये नमः। नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी। एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम्। प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम्। अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम्। ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रेस्तु विविधैः सौरैः
ऋग्यजुहुसामसंभवेः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुहुसामसंभवेः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम् प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुहुसामसंभवेः उपस्थाय महायोगं देवदेवं दिवाकरं
कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातःकाले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तमसमाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम् प्रातःकाले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तमसमाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनेव मन्त्रतः
खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम् प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम् ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमम् प्रातः काले तमध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवम् ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम् ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः अथोपतिष्ठेदादित्यमुदयन्तं समाहितः मन्त्रेस्तु विविधैः सौरैः ऋग्यजुहुसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः खद्योताय च शान्ताय कारणत्रये हेतवे
निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः षण्महोऽन्तस्थं प्रणमाम्येकपरदिनं त्वमेव विश्वं बहुधा जाते यज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भरगाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां गुरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तामात्मानं सर्वदेहिनां नमस्यामि परमज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्टिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैवगी एतद्वै सूर्यहृदयं जप्त्वा स्तौमनुत्तमं प्रातः काले मध्याह्ने नमस्कुर्यात् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यां ऋषिशृङ्गैर्निषेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवज्जुहुयाज्जातवेदसं ऋत्विकपुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः।